ओंभ्यो नमः श्री महागणपते नमः हरि ओम ओम गणानां त्वा गणपतिं हवामहे कविं कवीनां भविष्यवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतां शृण्वन्नोदिभिस्ते दशादनम् श्रीगुरुभ्यो नमः श्रीमहागणाधिपतये नमः हरिः ॐ ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानतु वः सङ्कल्पमानं प्रकल्पमानो भगवल्पमानमुपलब्धं क्लुप्तं श्रेयोऽवशेयायत्सम्भूतं भूतं चित्रकेतुप्रभामाभां सम्भान् ज्योतिष्मागुस्तेजस्वानाथवर्गुस्तवन्नभितपन्नुम् रोचनो रोचमानस्वभवानः कल्याणः दर्शा दृष्टादृशता विश्वरूपा सुदर्शनम् आप्यायमानाप्याय संवृतेर आपूर्यमाणापूज्यमाणा पूरयन्ते पूर्णापौर्णमासीय दापाप्रदाता नन्दोमोदप्रमोदः आवेशयन् निवेशयन् संवेशनसमुषां तस्यान्तः आभवन् प्रभवन् सम्भवन् सम्भूतो भूतः प्रस्तुतं विष्णुसगुस्तुतं कल्याणं विश्वरूपं शुक्रमृतं तेजस्वि तेजसमिद्धम् अरुणं बान्धवन्मरीचिमदभितपत्पस्वतु सविता प्रसविता दीप्तो दीपयन् दीप्यमानः ज्वलन् ज्वलिता सपनमितमम् सन्तपन्नो रोचनो रोचमानशुम्भोशुम्भमानो वामः सुतासं वदे प्रसुतासूयमानाभिषूयमाणाः पीते प्रपासं वादुस्तर्पयन्ति कान्ता काम्या कामजाता विस्मृति कामदुभ अभिशास्तानुमन्ता नन्दो मोदप्रमोदः आस्वादयन् निषादयन् सर्वं सातनसनो सन्नस्तम्भः आभूर्विभो प्रभो शम्भोर्भुवः पवित्रं भविष्यन् भूतो मध्यः यशो यशस्वानायुरमृतः जीवो जीविष्यन् स्वर्गो लोकः सहस्वान्तहीयानृणो ओजस्वान्तहमानः जयन्नभिजयन् सुद्रविणो त्रिविनोदाः आग्रपवित्रो हरिकेशो मोदप्रमोदानन्दः नभिजयन् सुद्रविणो त्रिविनोदाः आग्रपवित्रो हरिकेशो मोदप्रमोदः रणमजा पुण्डरीको विश्वजिदभिजितु आर्द्रसिन्वमानोऽन्नवान्नसमानिरावान् सर्वौषधस्वम्भरो महस्वान् ओजस्वान् सहमान्भरो महस्वान् यजत्ताजो वक्त्राः क्षुल्लकाशिपविष्टकाः सरिसरा सुशेरवः अजिरासोगविष्णवः इदानीम् तदानीमेतरहि क्षिप्रमचिरम् आसुर्निमेषः फणोद्रवन्न दिद्रवन्नो स्वरग्स्वरमाण आसुरासीयञ्जवः अग्निष्ठोमोक्षोऽपि रात्रोऽपि रात्रश्च रात्रश्चतो रात्रः अग्निर्ऋतुः सूर्यर्धश्चन्द्रमासुः प्रजापतिसंवत्सरो महाङ्कः।